विषय न्यायदर्शनं कक्षा कनिष्ठोपाध्यायः दर्शन शास्त्रस्य परिचय प्रस्तुतकर्ता डॉक्टर दीपक शर्मा प्राध्यापक राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय जयपुर। कनिष्ठोपाध्याय कक्षायां भवतां सर्वेषां स्वागतम्। बौद्धदर्शनं षष्ठोऽध्यायः। बौद्धदर्शनम् ऐतिहासिक कालक्रमेण जैन दर्शनस्य परवर्ती अस्ति। अस्येदं कारणं वक्तुं शक्यते यत् महावीर पर्यन्तं जैन तीर्थंकराणां अन्येषां दार्शनिकानां च साहित्ये कुत्रापि बौद्धदर्शनस्य उल्लेखो नास्ति, किन्तु महावीरस्य सिद्धान्ता बौद्धनिकायेषु उपलभ्यन्ते। अनेन सिद्ध्यति यत् बौद्धधर्मो जैनधर्मापेक्षया परवर्ती अस्ति। इदम् ऐतिहासिकं सत्यम् अस्ति। बौद्धदर्शनस्य प्रवर्तको भगवान् बुद्धः आसीत्। इयमपि ऐतिहासिकी घटना अस्ति। बुद्धस्य पूर्वनाम सिद्धार्थम् इति आसीत्। अस्य जन्म ईस्वीपूर्व 226 इत्यवर्तते। अस्य पिता शाक्यवंशीयो नृपः शुद्धोदन आसीत्। अस्य माता मायादेवी। अस्य जन्मनः एक सप्ताहान्तरमेव दिवंगता अभवत्। अस्य जन्मसमये कपिलवस्तुनो राजज्योतिर्विद्भिः भविष्यवाणी कृता यदमुष्य महाभिनिष्क्रमणं भविता धर्मप्रवर्तकश्चायं भवेत् इति। तदनुसारमेव सिद्धार्थः एकोनविंशति वर्षीयायां वयसि स्वपत्नी पुत्रौ परित्यज्य सांसारिक दुःखानां आत्यंतिक विनाशाय उपायान्वेषण प्रयोजनात् राजभवनमपि त्यक्तवान्। स चिरशान्तिलाभाय ज्ञानार्जनाय च गहनं वनं प्रविष्टवान्। ज्ञानान्वेषण प्रयत्ने सर्वप्रथमं स सांख्यतत्त्वविद अराड़कलामस्य शिष्यत्वे सत्यानुसंधानं कृतवान्। किंतु असंतुष्टे सति विविधस्थानेषु ज्ञानोपदेशानां श्रवणानन्तरं उरुवेलायां कठोर तपः कृत्वा आर्य सत्य चतुष्टयं विज्ञातवान्। तस्मात् तस्य निखिलं कल्मषं विनष्टं बुद्धत्वं च संप्राप्तम्। तदनन्तरं सर्वप्रथमं स सारनाथे कौंडिन्यादीन पंच शिष्यान उपदिश्य धर्मचक्रम प्रवर्तितवान्। जनकल्याणाय तस्योपदेशानां भाषा मागधी आसीत्। धर्मोपदेशं कुर्वाणस्य तस्य अशीतिवर्षीयं दीर्घजीवनं वैशाखमासस्य पूर्णिमायां कुशीनरस्थाने निर्वाणो जातः। बौद्धधर्मे वैशाखपूर्णिमायाः पर्याप्तं महत्त्वं स्वीक्रियते, यतो हि एषा तिथि बुद्धस्य जन्म निर्वाणयोः तिथिरस्ति। बौद्धधर्मे आचारमीमांसा। सांसारिक दुःखेभ्यो मुक्तये भगवता बुद्धेन जटिल दार्शनिकतां अनपेक्ष सरलतया आचार पद्धति प्रतिपादिता। बुद्धो गहना माध्यात्मिकतां प्रश्रयं न प्रददाति स्म। अतः श्रावस्तीत विहारस्य अवसरे मालुम्यपुत्रेन अध्यात्म विषये बुद्ध पृष्टः। तदा बुद्धः आचार मार्गमेव उपदेश बुद्धमतेन आर्य सत्य चतुष्टयम् एवं प्रकारेण निर्दिष्टम्। दुःखं दुःख समुदयः दुःख निरोधः दुःख निरोधगामिनी प्रतिपत्तिश्च। अर्थात् संसारः दुःखमयोस्ति। दुःखानां निदानं विद्यते। दुःखेभ्यो मुक्तिरपि लब्धुं शक्यते। मुक्तिमार्गोपि निर्धारितोऽस्ति। केवलम् आर्यजना एव एतान् प्राप्तुं शक्नुवन्ति। अनार्यास्तु यावज्जीवनं दुःखेष्वेव जीवन्ति। बुद्धमतानुसारेण आर्यसत्यमार्गस्य द्वादश कारणानि सन्ति। जरामरणं जातिः भवः
उपादानम तृष्णा वेदना स्पर्शः सदायतनम नाम रूपम विनयम संस्कारः अविद्या च। एषु प्रत्येकं पूर्वं प्रति परं कारणं अविद्यत। उदाहरणार्थं जरामरणयोः कारणं जातिरस्ति, जातेः कारणं भवो, भवस्य कारणं उपादानं भवति। एतानि द्वादश कारणानि आश्रित्य कार्यकारणभावस्य यः सिद्धान्तः प्रतिपादितोऽस्ति स बौद्धमते प्रतीत्यसमुत्पाद इत्युच्यते। प्रतीत्यसमुत्पादस्य तात्पर्यार्थो वर्तते कश्चचिद् वस्तुनः प्राप्तौ अन्यस्य वस्तुनः उत्पत्तिरिति। एवञ्चेत् अयं वस्तुतः सापेक्षः कारणतावादः इत्यपि वक्तुं शक्यते। प्रतीत्यसमुत्पाद एव बौद्धप्रतिपादितः कारणवादोऽस्ति। अयमेव मानवोत्पत्तिसन्दर्भे शृङ्खलाबद्धतां निर्दिशति। मानवोत्पत्तेः शृङ्खलायां द्वादश अङ्गानि त्रयः काण्डाश्च आसन्। प्रथमकाण्डे अतीतेन जन्मना सम्बद्धं निदानं विद्यते, फलतः अविद्याजन्यसंस्कारः जायन्ते। द्वितीयकाण्डे वर्तमानजीवनेन सम्बद्धं निदानमस्ति। यस्यान्तर्गतं विज्ञानतो भवपर्यन्तम् अष्टौ कारणानि जायन्ते। तृतीयकाण्डे भविष्यता सम्बद्धं निदानं भवति, तत्र जातिः जरामरणं चेति कारणद्वयं गृहीतमस्ति। तृतीयम् आर्यसत्यं दुःखनिरोधात्मकम् अस्ति। तस्य तात्पर्यमस्ति यत् कार्यं कारणम् आश्रित्य तिष्ठति चेत् कारणध्वंसः स्यात्, तदा कार्यमपि स्वतोध्वस्तं भवेत्। एवं चेत् मूलकारणं मूलकारणरूपम् अविद्यां विद्यया उन्मूलितां कुर्यात्, तदा तज्जन्यं किमपि कार्यं न भवितुं शक्नोति। चतुर्थम् आर्यसत्यं निर्वाण इत्यस्ति। अस्य प्राप्त्यै बुद्धेन मध्यमार्गस्य उपदेशः प्रदत्तः, अर्थात् निर्वाणप्राप्तये कठोरव्रतोपवासनादीनाम् आवश्यकता नापेक्षते। न च सर्वथा श्रमरहितम् आचरणं वा प्रशस्यते। उभयोर्मध्ये किम् अपेक्षणीयम् इति विचार्य भगवता बुद्धेन यः मार्गः प्रतिष्ठापितः स एव मध्यममार्गोऽस्ति। अस्य मध्यमार्गस्य अष्टौ अङ्गानि सन्ति, अत एव अयम् अष्टाङ्गिकमार्गो इत्यपि कथ्यते। अष्टाङ्गिकमार्गः बुद्धप्रतिपादितस्य मध्यममार्गस्य अष्टौ अङ्गानि एवं प्रकारेण सन्ति: सम्यक् ज्ञानं, सम्यक् सङ्कल्पः, सम्यक् वचनं, सम्यक् कर्मान्तं, सम्यक् आजीवः, सम्यक् व्यायामः, सम्यक् स्मृतिः, सम्यक् समाधिश्चेति। अस्य अष्टाङ्गिकमार्गस्य सम्यक् पालनेन निर्वाणः प्राप्यते। एतादृशी बौद्धानां मान्यता अस्ति। एवं प्रकारेण भगवान् बुद्धः अविद्याया मूलकारणं मत्वा ज्ञानेन तत्परिमार्जनस्य महत्त्वं प्रतिपादितवान्। शुद्धं ज्ञानं शुद्धां मनोवृत्तिं विना नैव प्राप्यते। शरीरशुद्धये भगवता बुद्धेन शीलसमाधिप्रज्ञादीनां महत्त्वं प्रतिपादितम्। शीलस्य अन्तर्गतम् अहिंसा, सत्य, अस्तेय, ब्रह्मचर्य, अपरिग्रहाणां समावेशो भवति। अत्र नैतिकसुखसाधनानां परित्यागोऽपि गृहीतः। समाधि द्वितीयसाधनमस्ति। समाधेः पूर्वं जन्म, स्मृति, उत्पत्ति, विनाशादीनां ज्ञानं, बाधकनियमानां बोधश्चापेक्षते। प्रज्ञा तृतीयं साधनमुच्यते। प्रज्ञापि त्रिधा प्रतिपादिता: श्रुतमयी प्रज्ञा, चिन्तामयी प्रज्ञा, भावमयी प्रज्ञा चेति। बौद्धदर्शनस्य धार्मिको विकासः। बौद्धधर्मे महायानसम्प्रदायः थेरावादं स्वीकृतवान्, अत एव तस्य अपराहीनयान ज्ञानसंज्ञापि सञ्जाता। बौद्धधर्मस्य विविधेषु यानेषु बोधिविषये अर्थात् जीवन्मुक्तिनिरूपणविषये एकरूपता नास्ति। एषां त्रयाणां यानानां तिस्रो जीवन्मुक्तयः सन्ति।
श्रावक बोधि प्रत्येक बुद्धिधनो भी सम्यक संबोधिश्चेति। एषां सर्वेषां साधना पद्धति भिन्नास्ति, बौद्ध दर्शनस्य विकासो बौद्ध धर्मेण सह नैव जातः। यदा बौद्ध धर्मस्य प्रचण्डः प्रचारः आसीत् तदा बौद्ध दर्शनस्य सिद्धान्तः अस्तं प्रायः आसन्। किन्तु यदा कदा बौद्ध विदुषां बुद्धोपदेशानां गांभीर्ये प्रवेशो जातः तदारभ्य बौद्ध धर्म स्वतः एव शिथिलो जातः। प्रारंभे बौद्ध दर्शन चतुर्षु संप्रदायेषु विभक्तम् आसीत्। एषां संप्रदायानां नामानि आसन्। वैभाषिक संप्रदायः, सौत्रांतिक संप्रदायः, योगाचार संप्रदायः, माध्यमिक संप्रदायश्च। वैभाषिक संप्रदायः, वैभाषिक मतानुसारेण इंद्रिय जन्य ज्ञानमयस्य बाह्य जगतो मिथ्यात्वं नैव भवितुं शक्नोति। आंतरतत्वस्य मनसोपि स्वतंत्रता स्वसत्ता अस्ति। बाह्य पदार्थानां ज्ञानाय इंद्रियाणां आंतरतत्वेन सहयोगस्य आवश्यकता नास्ति। आंतरतत्वान्यपि बाह्य पदार्थ निरपेक्षं ज्ञानं प्रति कारणभूतानि वर्तन्ते। एवं उभयो पदार्थयो स्वतंत्र सत्ता सिद्ध्यति। सौत्रांतिक संप्रदायः, सौत्रांतिक मते बाह्यार्थानुमेयवादः स्वीक्रियते। एतदनुसारेण बाह्य पदार्था इंद्रिय ज्ञान गम्या न सन्ति। यतो हि पदार्था क्षणिका सन्ति। परिणाम स्वरूपं इंद्रियार्थ सन्निकर्ष काले ज्ञानानुभव काले च पदार्था परिवर्तिता एव जायन्ते। अतएव तस्मिन् क्षणे पदार्थान्तरमेव अभिमुखं भवति। एवं बाह्य पदार्थानां सत्ता प्रत्यक्ष गम्या नास्ति, अनुमानेनैव तद्विज्ञायते। अयं सिद्धान्त एव बाह्यार्थानुमेयवादो भवति। योगाचार संप्रदायः, योगाचारस्य सिद्धान्त विज्ञानवादो अस्ति। विज्ञानवादस्य विचारधारानुसारेण बाह्यसत्तायाः अस्तित्व एव स्वीकर्तुं नैव शक्यते। यतो हि बाह्यजगतः प्रयोजनकाले मनसि निपतितस्य प्रतिबिम्बस्य आधारेणैव तद्विज्ञायते। अत्र प्रतितेराधारः ज्ञानमस्ति। अत एव ज्ञानम् अथवा विज्ञानमेव सत्यतत्त्वमस्ति। चित्तं मनसि इत्याद्या विज्ञानस्यैव संख्या अस्ति। विज्ञानमेव चेतन क्रिया संबंध वशादेव चित्तमित्युच्यते। मनः क्रिया संबंध वशादेव मन इति कथ्यते। विषय ग्रहणस्य साधनतया एव विज्ञानं सिद्धयति। माध्यमिक संप्रदायः, माध्यमिकानां सिद्धान्तः शून्यवादोऽस्ति। शून्यवाद मतानुसारेण बाह्य पदार्थोऽपि सत्यं नास्ति, अंतरपदार्थोपि सत्यं नास्ति, विज्ञानमपि सत्यं नास्ति। शून्यमेव सत्यं वर्तते। अत शून्यं किमस्ति इति विचार्यते। शून्यं किम् अभावोऽस्ति। अत्र माध्यमिकानां मम मतं वर्तते यत् शून्यं न तु भावरूपमस्ति न चाभावरूपमेवास्ति। इदं तु अनिर्वचनीयं विद्यते। सर्वेभ्यो भिन्नतया एवास्य शून्यसंज्ञा अस्ति। इदमेव बौद्धदर्शनस्य अन्तिमं सत्यमस्ति। तथा हि सर्वप्रथमं वैवासिकसंप्रदायेन बाह्यार्थस्य प्रत्यक्षसत्ता स्वीकृता। तत्पश्चात् सौत्रान्तिकेन बाह्यार्थानुमेयवादस्य सिद्धान्तः प्रतिपादितः। तदनन्तरं योगाचारेण विज्ञानमात्रस्य सत्ता अङ्गीकृता। अन्ते च माध्यमिकेन शून्यमेव परं तत्त्वमिति संसाधितम्। एषु संप्रदायेषु वैभाषिकहीनयानं स्वीकरोति, अवशिष्टाश्च त्रयः संप्रदायाः महायानं स्वीकरोति।